ओम मुनित्रयं नमस्कृत्य तदुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। सर्वेभ्यः श्रोतृभ्यः नमः। अस्माभिः गतपाठे यद्यत् पठितं तद् एकवारं स्मरामः। वयं वैयाकरणसिद्धान्तकौमुदी इत्याख्यस्य ग्रन्थस्य तत्र हलन्तपुल्लिङ्गप्रकरणं पठन्तः स्मः। प्रकरणस्यास्य अस्माकं क्रमे तत्र 75तमः पाठः गतपाठः प्रवृत्तः। अस्मिन् 75तमे पाठे वयं तत्र कांश्चन षकारान्तान् शब्दान् पठितवन्तः। विशेषेण पिपक्ष इति षकारान्तः शब्दः सन्नन्तः साधितः। तस्य च पिपक् पिपग् एवं रीत्या रूपाणि भवन्ति इति उक्तम्। तत्र स्कोः संयोगाद्योरन्ते च इति कलोपं प्रति कुत्वस्य असिद्धत्वात् संयोगान्तलोपः एव भवति इति अस्माभिः दृष्टम्। एवमेव विवक्ष इत्यस्य षकारान्तस्य अपि रूपाणि अस्माभिः तत्र साधितानि। तत्र विवक् विवग् इत्यादीनि रूपाणि दृष्टानि। एवमेव दिधक्ष इत्यस्यापि दिधक् दिधग् दिधक्षौ दिधक्षः इति इमानि रूपाणि साधितानि। एवञ्च गतपाठे पिपक्ष विवक्ष दिधक्ष इति षकारान्तत्वेन रूपत्रयम् अस्माभिः तत्र साधितं। तदनन्तरं सकारान्ताः शब्दाः पठितुम् आरब्धाः। तत्र पिसगतौ इति धातुः स्वीकृतः। तस्मात् सुष्ठु पेसति इत्यस्मिन् अर्थे सुपिस् इति सकारान्तः शब्दः साधितः क्विपिसति। सुपीः सुपिसौ सुपिसः सुपिसा सुपीर्भ्यां सुपीषु सुपिष्षु इत्येवं रीत्या तत्र रूपाणि साधितानि। एवमेव तुसखण्डने इत्यस्मात् नाम सु उपसर्गपूर्वकात् तुस्खण्डने इति धातोः क्विपिसति अपि तत्र सुतुः सुतुसौ सुतसः इति इमानि रूपाणि अपि साधितानि। ततः तत्र सकारान्तेषु विशिष्टः शब्दः कश्चन पठितः। स च शब्दः विद्वस् इति शब्दः। तस्य विद्वान् विद्वांसौ विद्वांसः हे विद्वन् विद्वांसौ विद्वांसः इति सुटिपरतः रूपाणि दृष्टानि। तत्र विदधातोः शत्रुप्रत्ययः भवति। शत्रु इत्यस्य स्थाने च वसु इति आदेशः भवति। विदेहे शत्रुवसु इति अपि तत्र अस्माभिः दृष्टम्। ततः बहुवचने नाम शसादि विभक्तिपरतः विशेषः कश्चन एकेन सूत्रेण तत्र पठितः। तच्च सूत्रं वसोः सम्प्रसारणम् इति दृष्टम्। सूत्रस्य अर्थः अस्माभिः दृष्टः। वस्वन्तस्य भस्य सम्प्रसारणं स्यात् इति। तत्र विद्वस् शस् इत्यवस्थायां सम्प्रसारणे सति पूर्वरूपे च सति विदुस् अस् विदुषस् षत्वे च सति विदुषस् सस्य ऋत्वे विसर्गे च सति विदुषः इति रूपं
अस्माभिः साधितम्। एवञ्च प्रथमविभक्तिद्वये अस्माभिः गतपाठे तत्र रूपाणि साधितानि। तृतीयाविभक्तितः आरभ्य यानि रूपाणि भवन्ति तानि रूपाणि तु इदानीमग्रे साधनीयानि वर्तन्ते, वक्तव्यानि तानि रूपाणि वर्तन्ते। तत्तद्रूपे यदि कश्चन विशेषः सः विशेषः स्मर्तव्यः वर्तते, तत्तु वयम् अग्रिमे पाठे द्रक्ष्यामः। गतपाठस्य अन्ते व्याख्यायाः पङ्क्तयः तत्र इत्थम् अस्माभिः पठिताः। तत्र उक्तं वसोः सम्प्रसारणं प्रत्ययग्रहणपरिभाषया वसोरिति तदन्तग्रहणं भस्य इत्यधिकृतं। ततः तदाह वस्वन्तस्येति पूर्वेति शशिवकारस्य उत्वे विदु अस् इति स्थिते सम्प्रसारणाच्च इति पूर्वरूपे विदुस् इति स्थिते प्रत्ययावयवत्वात् सस्य षत्वमित्यर्थः। षत्वतुकोरसिद्धः इति पूर्वरूपस्य असिद्धत्वं न शङ्क्यं। पदान्तपदाद्योरेकादेशे एव तत्प्रवृत्तेः इति व्याख्यायाः इमाः पङ्क्तयश्च गते पाठे अस्माभिः तत्र पठिताः। ततः तत्र अग्रे अधुना पठनीयं वर्तते। गतपाठः च अयम् अस्माकं क्रमे 75तमः पाठः सम्पन्नः। अधुना अस्माकं क्रमे हलन्तपुल्लिङ्गप्रकरणस्यास्य 76तमः पाठः आरब्धो भवति। तत्र अग्रे उच्यते, व्याख्यात्रा अग्रे सप्तमी विभक्तेः बहुवचनस्य एव विषये चर्चा क्रियमाणा वर्तते। परन्तु वयं तावत् गतपाठे द्वितीया विभक्तिं यावन्ति एव रूपाणि साधितवन्तः। तृतीया विभक्तितः आरभ्य यानि रूपाणि सम्भवन्ति तानि अपि रूपाणि अत्र वयं सकृत् वदामः। तृतीया विभक्तेः एकवचने तत्र विदुषा इति रूपं, नाम तदेव अजादिविभक्तिः यत्र यत्र परतः भवति तत्र तत्र, नाम यत्र यत्र भत्वं लप्स्यते तत्र तत्र वसोः सम्प्रसारणम् इत्यनेन वस् इत्यस्य, नाम विद्वस् इति शब्दे वकारस्य सम्प्रसारणं पूर्वरूपं च भविष्यति। विदुस् इति स्थितिः सर्वत्र लप्स्यते। सम्यक्, विदुषा इति। द्विवचने तत्र विद्वस् भ्याम् इत्यवस्थायां तदेव वसुस्रंसु ध्वंस्वनुडहां दः इत्यनेन विद्वस् इत्यत्र सकारस्य दकारः भवति। विद्वद्भ्यां मेलनेन विद्वद्भ्याम् इति रूपं तत्र सिद्धं भवति। सम्यक्। ततः बहुवचने भिस् प्रत्ययो भवति, तत्र विद्वद्भिः इति रूपं सिद्धं भवति। ततः तत्र चतुर्थी विभक्तेः एकवचने पुनः भत्वं लभ्यते इति कृत्वा तत्र वसोः सम्प्रसारणम् इत्यनेन सम्प्रसारणं भवति। अतः विदुस् विदुषे षत्वं विदुषे इति रूपं सिद्धं भवति।
द्विवचने पूर्ववत् विद्वद्भ्याम् अर्थात् वसु स्रंसु ध्वंसनुडहान्दः इत्यनेन दत्वं भवति। भ्यसि परतः विद्वद्भ्यः। षष्ठी क्षन्तव्यः। पंचमी एकवचने ङसि प्रत्यये सम्प्रसारणं भवति, विदुषः इति रूपं भवति। द्विवचने विद्वद्भ्यां, बहुवचने विद्वद्भ्यः पूर्ववत् रूपे। षष्ठी विभक्तेः एकवचने विदुषः, पंचमी एकवचनवदेव। द्विवचने विदुषोः, यतोहि अत्रापि भत्वं लभ्यते, अतः विदुषोः इति रूपं। बहुवचने विदुषां, यतोहि आमि परतः अत्रापि भत्वं लभ्यते, अतः विदुषाम् इति सिद्ध्यति। सप्तमी विभक्तेः एकवचने विदुषि, सम्यक् अत्रापि सम्प्रसारणं भवति। द्विवचने विदुषोः, बहुवचने विद्वद्सु, नाम विद्वस् इति भवति। विद्वस् सु इत्यवस्थायां दकारस्य सकारस्य दत्वं भवति वसुस्रंसु ध्वंसनुडुहान्दः इत्यनेन। तस्य दकारस्य च स्थाने तत्र विकल्प, नाम खरिच इत्यनेन चर्त्वं भवति। विकल्पेन इति न, चर्त्वं भवति, तावदेव। दकारस्य तकारः आगच्छति। विद्वत् सु, विद्वत्सु। तदेव व्याख्यात्र अग्रे उच्यमानं वर्तते। सुपि दत्वे चर्त्वं, नाम सुपि परतः प्रकृते वसुस्रंसु ध्वंसनुडुहान्दः इत्यनेन दत्वं भवति, ततः तस्य चर्त्वं भवति। अतः विद्वत् सु इति रूपं तत्र लभ्यते इति भावः। एवञ्च विद्वस् इति शब्दसम्बन्धीनि इमानि रूपाणि सर्वासु विभक्तिषु सर्वेषु च वचनेषु भवन्ति इति कश्चन अत्र वर्तते विशेषः। अग्रे अधुना पश्यामः, कोऽयम् अग्रिमः सकारान्तः शब्दः ग्रन्थकारेण स्वीक्रियमाणः वर्तते। तत्र व्याख्याता इङ्गितं करोति सेदिवान् इति। मूले पश्यन्तु, सेदिवान् इति रूपं प्रदत्तं वर्तते किल। ततः पूर्वं तु तत्र उक्तमेव विदुषः विदुषा वसुस्रंसु इति दत्वं विद्वद्भ्याम् इत्यादि तानि रूपाणि तु साधितानि। सेदिवान् इति कश्चन शब्दः उच्यमानः वर्तते। कथयति व्याख्याता, नाम मूलतः कथमत्र का प्रकृतिः, कश्च प्रत्ययः इति मूलतः विचारयति व्याख्याता। कथयति षड्ल विशरणगत्यवसादनेषु इति धातुः। धातुः कः? षड्ल इति, लुदित् धातुः। लकारस्य इतसंज्ञा भवति, षद् इत्येव अवशिष्यते। कथयति धात्वादेः शहसः, नाम षद्, नाम लु इत्यस्य तु इतसंज्ञा भवति, उपदेशे जननासिक इत इत्यनेन अवशिष्यते किं? षद्। तत्र षकारः यः वर्तते तस्य धात्वादेः शहसः इत्यनेन सूत्रेण षकारस्य सकारः भवति। समीचीनं। का स्थितिः लभ्यते? सद् इति। सम्यक्। ततः अग्रे उच्यते भाषायां सदवसश्रुवः इति लिटः क्वसुः। सम्यक्। तत्र लिटः स्थाने न अत्र यः धातुः वर्तते सद्, तस्मात् प्रत्ययः विधीयते लिट्। केन? परोक्षे लिट् इत्यनेन। अग्रे तत् सूत्रं पठिष्यते। सम्यक्। तर्हि अस्य लिटः स्थाने तत्र क्वसु इति प्रत्ययः विधीयते। केन? भाषायां सदवसश्रुवः इति अग्रे पठिष्यते। सम्यक्। तत्र सद्
क्वसु इति स्थितिः जायते। क्वसु इत्यत्र उकारः यः वर्तते तस्य लोपः भवति, ककारः यः वर्तते तस्यापि लोपः भवति। सम्यक्। अतः तस्य वस् इति अवशिष्यते। सम्यक्। अतः तत्र सद् वस् इति स्थितिः लभ्यते। तदेव क्वसु, क्वसु इत्यत्र व्याख्याता अपि कथयन् अस्ति उकावितौ। नाम क्वसु इत्यत्र यः उकारः वर्तते, ककारः च यः वर्तते, तस्य तयोः द्वयोः अपि इतसंज्ञा भवति इति भावः। वस् इत्येव अवशिष्यते इति भावः। सम्यक्। अग्रे कथयति लिटिधातोरनभ्यासस्य इति द्वित्वं। सम्यक्। नाम लिटि परतः धातोः द्वित्वं भवति। तर्हि परतः लिट् वर्तते, नाम लिटः स्थाने क्वसु इति आदेशः कृतः वर्तते। स्थानिवद्भावेन क्वसु इति प्रत्यये अपि लिटः धर्मः अस्ति एव। अतः तत्र लिटि नाम क्वसुं लिटं मत्वा लिटिधातोरनभ्यासस्य इत्यनेन सूत्रेण तत्र द्वित्वं भवति। द्वित्वात् परं स्थितिः लभ्यते सद् सद् वस्। सम्यक्। अग्रे कथयति हलादिशेषः, नाम तत्र हलादिः शेषः इति सूत्रमेव वर्तते। तेन सूत्रेण प्रकृते नाम द्वित्वानन्तरं पूर्वखण्डः यः वर्तते, नाम प्रथमः सद् इति यः वर्तते तस्य आदि हल् अवशिष्यते, अन्ये हलः लुप्यन्ते, नाम स इत्येव अवशिष्यते। अकारः च दकारः यः अन्यः हल् वर्तते तस्य लोपः भवति। किम् अवशिष्यते? स नाम सकारः अकारश्च। स सद् आहत्य का स्थितिः लभ्यते? स सद् वस्। सम्यक्। अग्रे कथयति अत एक हल् मध्ये इति एत्वाभ्यासलोपौ। इदं सूत्रम् अग्रे तिङन्तप्रकरणे तत्रापि भुवादिप्रकरणे अस्माभिः पठिष्यते। सम्यक्। सूत्रम् एवं भवति अत एक हल् मध्येनादेशादेर्लिटि इति। एतेन सूत्रेण एत्वाभ्यासलोपौ भवतः, नाम अभ्यासः यः वर्तते, नाम द्वित्वानन्तरं प्रथमः यः वर्तते कः? स इति, तस्य लोपः भवति। अवशिष्टः कः? सद् वस्। यः सद् वर्तते तत्र यः सकारात् परतः अकारः वर्तते तस्य अकारस्य एकारः भवति। का स्थितिः जायते? सेद् वस्। सम्यक्। सेद् वस् इत्यवस्थायाम् अग्रे कथयति वस्वेकाजाद्घसाम् इति इट्। एवं खलु? इदम् एकं सूत्रम् अस्माभिः अग्रे पठिष्यते। तत्र तस्य सूत्रस्य अर्थः भवति यत् कृतद्विर्वचनानां धातूनाम् एकाचाम् आकारान्तानां घसेश्च वसौ इडागमः भवति। एतेन प्रकृते इडागमः भवति। सम्यक्। अतः वस् इति यः वर्तते तस्य वकारस्य इडागमः एतेन सूत्रेण भवति। सप्तमाध्यायस्य द्वितीयपादस्य सप्तषष्टितमम् इदं सूत्रं भवति। समीचीनम्। अतः तत्र सेद् इ वस्, नाम वसः इडागमः कृतः चेत् सेद् इ वस्, सेदिवस्
तदेव कथयति। सेदिवस् शब्दः नाम एवं प्रकारेण सेदिवस् इति शब्दः सिद्धो भवति इति भावः। सम्यक् अग्रे कथयति। ततः सुः अर्थात् सेदिवस् इत्येतस्मात् शब्दात् सु इति प्रत्ययो भवति इति भावः। सेदिवस् सु। सम्यक् अग्रे कथयति। उगित्वान् नुम् उगितचां सर्वनामस्थाने धातोः कुतः यतोहि क्वसु इति प्रत्ययः किल विहितः, सः उदित् वर्तते, अतः नुमागमः भवति। अतः सेदिव न स् सु। सम्यक् अग्रे कथयति। सान्तमहतः इति दीर्घः। सेदिवनस्सु इत्यत्र नकारात् पूर्वं यः अकारः वर्तते तस्य दीर्घः भवति, एवं खलु। सेदिवा न स सु। सम्यक् अग्रे कथयति। सुलोपः अर्थात् हल्ङ्याभ्यो दीर्घात् श्रुतिस्पृक्तं हल् इत्यनेन सूत्रेण सोर्लोपः भवति, एवं किल। सेदिवा न स। अग्रे कथयति। सस्य संयोगान्तलोपः नाम सकारः यः वर्तते तस्य संयोगान्तस्य लोपः इत्यनेन लोपः भवति। सेदिवान् इति रूपं तत्र सिद्धं भवति। सम्यक् अग्रे कथयति। तस्य असिद्धत्वात् न लोपो न नाम सेदिवानस् इत्यत्र इदानीं न लोपः प्रातिपदिकान्तस्य इत्यनेन नकारस्य लोपः प्राप्तः भवति, परन्तु सः न लोपः अत्र न भवति। कुतः न भवति? यतोहि न लोपः प्रातिपदिकान्तस्य इत्यस्य दृष्टौ संयोगान्तलोपः यः वर्तते सः असिद्धः, नाम अत्र सकारस्य लोपः एव नास्ति। न लोपः प्रातिपदिकान्तस्य इत्यस्य दृष्टौ। यदि सः अत्र अन्ते नकारमेव न पश्यति, सकारं पश्यति, तर्हि नकारस्य लोपं कर्तुमपि नार्हति। असिद्धत्वं च पूर्वत्रासिद्धम् इत्यनेन, एवं किल। त्रिपाद्यामपि पूर्वं प्रति परशास्त्रस्य असिद्धत्वम् इति तत्र अधिकारसूत्रेण यदस्माकं कृते उचितं, यत् अस्माकं कृते यत् सूचितं तत्कारणात्। सम्यक् अग्रे कथयति। सान्तवस्वन्तत्वाभावात् न दत्वम् इति भावः। नाम सेदिवान् इति यद् अवशिष्यते तस्य सान्तत्वं नास्ति, वस्वन्तत्वमपि नास्ति। सान्तत्वमासीत् परन्तु सकारस्य तु लोपः जातः, वस्वन्तत्वमपि नास्ति। अतः वसुस्रंसु ध्वंस्वर्णः अन्तः इत्यनेन सूत्रेण प्रकृते दकारः अथवा दत्वम् अर्थात् दकारादेशः न भवति इति भावः। सम्यक् इति कश्चन विशेषः प्रथमाविभक्तेः एकवचने प्रक्रियागतः विशेषः अत्र मूलतः दृष्टः। अयं सर्वोऽपि विशेषः अस्माभिः सूक्ष्मतया बुद्धौ स्थापनीयः, यतोहि वयं तत्र अचिरेण अग्रे कञ्चन विशिष्टं सिद्धान्तं प्रकृते श्रोष्यामः। अतः भवतु। अग्रे कथयति। सेदिवांसौ मूले प्रथमाविभक्तेः द्विवचनस्य रूपं खलु प्रदत्तं वर्तते। सेदिवांसौ तत्र कथयति। नुमि अर्थात् मूलतः शब्दः यः साधितः सेदिवस्, एवं खलु।
सः तु तथैव भवति, सा प्रक्रिया तथैव भवति। धातोः ततः लिट् कुय् ततः तस्य क्वसु इति आदेशः धातोः द्वित्वादिकम् अभ्यासकार्यम् इडागमः वस्वेकाजाद् घसामि इत्यनेन, एवं किल। अतः सः सर्वोऽपि विषयः अस्माभिः तत्र बुद्धौ स्थापनीयः, यतोहि अग्रे अत्र सैद्धान्तिकी काचित् चर्चा करिष्यते। सम्यक्। सेदिवांसौ कथयति नुमि अर्थात् सेदिवस् औ नुम् भवति, सेदिवनस औ सान्तमहतः इति दीर्घः, एवं खलु। सेदिवानस औ एवं किल। तर्हि सेदिवानस औ इत्यवस्थायां नकारस्य अनुस्वारः केन, नश्चापदान्तस्य झलि इत्यनेन। सेदिवांस् औ सेदिवांसौ, यथा विद्वांसौ इति साधितं खलु, तद्वत् सेदिवांसौ इति रूपं सिद्धं भवति। सम्यक्। ततः बहुवचने रूपं प्रदत्तम् अस्ति मूले, किं? तत्र सेदिवांसम् इति, क्षन्तव्यः, सत्यं बहुवचने सेदिवांसः इति रूपं मूले प्रदत्तं वर्तते, एवं खलु। तत्र तदेव सेदिवस् जस् नुम्, अपि च सान्तमहतसंयोगस्य इत्यनेन दीर्घः, सेदिवान् स् अस्, सेदिवांसस् नकारस्य अनुस्वारः, सेदिवांसस् सस्य ऋत्वे विसर्गे सति सेदिवांसः इति रूपं तत्र सिद्धं भवति। सम्यक्। ततः अग्रे कथयति ननु उक्तरीत्या निष्पन्नात् सेदिवस् शब्दात्, नाम एतावता अस्माभिः प्रथमाविभक्तिः खलु साधिता वर्तते, द्वितीयाविभक्तेः एकवचनमपि साधयितुं शक्यते। मूले पश्यन्तु, सेदिवांसम् इत्युक्तम्, एवं किल। नाम अम् इति प्रत्ययः परतः भवति, नुमागमः भवति, सान्तमहतः संयोगस्य इत्यनेन दीर्घो भवति, सेदिवानस् अम्, अत्रापि नकारस्य अनुस्वारो भवति, सेदिवांसम् इति रूपं तत्र सिद्धं भवति। सम्यक्। ततः अग्रे द्विवचने प्रथमाविभक्तेः द्विवचनवदेव रूपं ज्ञातव्यं। किं? सेदिवांसौ। बहुवचने किं रूपं स्यात्? तत्र कश्चन सिद्धान्तः अस्ति। रूपं भविष्यति सेदुषः, यथा विदुषः इति रूपं साधितं खलु विद्वस् शब्दस्य, तद्वत् सेदिवस् शब्दस्य किं रूपं? सेदुषः। परन्तु तत्र कश्चन पूर्वपक्षः, तस्य पूर्वपक्षस्य च निरासः अधुना अग्रे अत्र क्रियते। कथयति ननु उक्तरीत्या निष्पन्नात् सेदिवस् शब्दात्, नाम यथा अस्माभिः सेदिवस् शब्दः साधितः एव मूलतः, नाम मूलतः धातुं स्वीकृत्य क्वसु इत्यादि प्रत्ययान् विधाय, प्रत्ययादिकं च विधाय। सम्यक्। कथयति शसि वसोः सम्प्रसारणम् इति वकारस्य उत्वे, नाम शस् परतः भवति, का स्थितिः लभ्यते? सेदिवस् शस्, वसोः सम्प्रसारणमिति वकारस्य उत्वे, नाम एतेन वकारस्य स्थाने उत्वं विधीयते। सेदि उ अस्
अस् नाम द्वितीयः अस् शस् इत्यस्य। सम्यक्। का स्थितिः जाता? से नाम सम्प्रसारणानन्तरं का स्थितिः जाता? सेदि उ नाम वस् इत्यस्य वकारस्य सम्प्रसारणं, वसोः सम्प्रसारणम् इति पठितं खलु। सेदि उ अस् अस् पूर्वरूपे नाम वस् इत्यस्य यः अस् अस्ति तस्य यः अकारः सः उकारेण सह नाम उकार अकारयोः पूर्वरूपं भवति, नाम उ इत्येव भवति। का स्थितिः जायते? सेदि उस् अस् एवं खलु। कथयति? इकारस्य यणि नाम सेदि इत्यत्र यः इकारः वर्तते तस्य स्थाने यणं भवति। सेदय उस् क्षन्तव्य आं सत्यं सेदय उस् अस् सेद्युस् अस् मेलनेन सेद्युसस् षत्वं सेद्युषस् सस्य रुत्वविसर्गे सति सेद्युषः इति कथयति। इति स्यात् नाम इति रूपं स्यात्। एतद् अनिष्टम् अस्ति। एतद् रूपं तु अपेक्षितमेव नहि। एवं खलु। अपेक्षितं च यद् रूपं तद् वर्तते सेदुषः इति। परन्तु एवं वसोः सम्प्रसारणम् इत्यस्य प्राप्त्या नाम आदौ सेदिवस् इति शब्दस्य सम्पादनं कृत्वा निर्माणं कृत्वा तदनन्तरं वसोः सम्प्रसारणम् इत्यनेन सम्प्रसारणं च विधाय सेद्युषः इति रूपम् अनिष्टं स्यात्, तन्नापेक्षितं। कथयति? ततश्च सेदुषः इति वक्ष्यमाणं रूपम् अयुक्तं। नाम तथा यदि स्यात् तर्हि यद्रूपं वक्ष्यते अग्रे क्व मूले अपि च यद्रूपं भवति किं रूपं? सेदुषः इति रूपं तद् अयुक्तं नाम तद् न युज्येत। यतोहि प्रक्रिया तु एवम् अत्र जायमाना वर्तते। एवं किल? तत्र कथयति पुनः पूर्वपक्षी कथयन्नस्ति न च शसि भविष्यति भविष्यत् सम्प्रसारणरूपकार्यं पर्यालोच्य पूर्वमेव इट् न प्रवर्तते इति पूर्वपक्षः स्वकीयं पक्षं दृढीकुर्वन् इतोपि कांश्चन विचारान् कथयन्नस्ति। नाम एवं न वाच्यं किन्न वाच्यं न च वाच्यं वाच्यम् इत्यत्र अन्वयः वर्तते। न च वाच्यं किन्न वाच्यं नाम शसि भविष्यति नाम अग्रे शस् भविष्यति सेदिवस् इति शब्दात् भविष्यत् सम्प्रसारणरूपकार्यं नाम यत् सम्प्रसारणम् अत्र करिष्यते केन? वसोः सम्प्रसारणम् इत्यनेन इति पर्यालोच्य नाम आदौ एव तत् पर्यालोचनं कृत्वा नाम एतादृशं चिन्तनम् अथवा एतादृशं विमर्शम् आदौ एव कृत्वा कथयति पूर्वमेव इट् न प्रवर्तते नाम पूर्वमेव इट् तत्र न प्रवर्तते। कुतः? पदावधिक अन्वाख्यान अभ्युपगमादिति वाच्यम्। एवं खलु। नाम पदावधिकम् अन्वाख्यानम् अस्माभिः कर्तव्यं वर्तते। पदावधिकम् अन्वाख्यानं नाम समग्रस्य पदस्य समग्रम् अवधिं सम्यक्तया ज्ञात्वा तस्य आरम्भात् आन्तं यावत् समग्रामपि प्रक्रियां विज्ञाय तत्र वयम् अत्र इटं न कुर्मः इति। एवं खलु। पदावधिक अन्वाख्यानं नाम तदेव प्रकृतिप्रत्ययविभागपूर्वकं व्युत्पादनं शब्दस्य व्युत्पादनं
एवं खलु अन्वाख्यान अभ्युपगमात् इति वाच्यं। नाम अत्र समग्रं पदं सेदुषः इति अपेक्षितं प्रकृते इट् यदि भवति तर्हि अनिष्टता भवति। सम्यक्। अतः अग्रे प्रकृते शशि परतः सम्प्रसारणं कर्तव्यं वर्तते। सम्प्रसारणत्वेन तत्र अचपरकत्वं लप्स्यते। तस्मात् इट् यः श्रूयमाणः वर्तते वस्वेकाजात् घसाम् इत्यनेन यः इट् क्रियते तस्य स्थाने यण् भविष्यति। अतः प्रकृते इट् न प्रवर्तते इति वक्तुं न शक्यते। कुतः? तत् कथयति। एवमपि बहिर्भूत यजादि असर्वनामस्थानस्वादिप्रत्ययनिमित्तक भसौन्यापेक्षतया सम्प्रसारणस्य आङ्गस्य बहिरङ्गत्वेन इडागमस्य एव अन्तरङ्गत्वात् प्रथमं प्रवृत्तेः। एवं खलु? नाम प्रकृते वसोः सम्प्रसारणम् अस्य बह्व्यः अपेक्षाः वर्तन्ते। पश्यन्तु किम् उक्तवान्। बहिर्भूताः के वर्तन्ते? यजादि सर्वनामस्थानस्वादिप्रत्ययनिमित्तकभसौन्यापेक्षतया। नाम अस्मात् शब्दात् बहिः तिष्ठति यः शस् इति प्रत्ययः, सेदि वस् इति मूलशब्दात् बहिः अस्ति। नाम अस्मात् परतः विधीयते यः शब्दः शस्, तत्कारणात् अस्य भत्वं प्राप्यते। अतः तादृशस्य शसः अपेक्षां करोति भसौन्यार्थं। सम्प्रसारणस्य आङ्गस्य नाम अङ्गाधिकारे यत् सम्प्रसारणं वसोः सम्प्रसारणम् इति उक्तं वर्तते। पुनः वदामि, अङ्गाधिकारे वसोः सम्प्रसारणम् इति यदुक्तं वर्तते तस्य बहिरङ्गत्वं प्रकृते वर्तते। कथयति इडागमस्य एव अन्तरङ्गत्वात् वस्वेकाजात् घसाम् इति तु सप्तमाध्यायस्य द्वितीयपादे षष्ठितमं यत् सूत्रं वर्तते तस्य तु अन्तरङ्गत्वं वर्तते। यतोहि तस्य वसोः सम्प्रसारणमिति सम्प्रसारणवत् अपेक्षाः न सन्ति। अतः तस्य अन्तरङ्गत्वं वर्तते। अतः अन्तरङ्गत्वात् इट् अत्र प्रथमतया प्रवर्तत एव। इटः एव अत्र प्रथमतया प्रवृत्तिः अन्तरङ्गत्वात्। तदनन्तरं सम्प्रसारणम् अत्र क्रियेत। नाम एवं खलु? तदेव कथयति परात् अन्तरङ्गस्य बलवत्वादित्यतः आह। नाम परशास्त्रापेक्षया अपि अन्तरङ्गशास्त्रस्य बलवत्वं भवति भोः। परन्तु प्रकृते परशास्त्रं वस्तुतः वस्वेकाजात् घसाम् इति वर्तते, वा न वा? सप्तमाध्यायस्य द्वितीयपादस्य षट्सप्ततितमं सूत्रं वर्तते। एवं किल? पूर्वशास्त्रं तु वसोः सम्प्रसारणमिति वर्तते। षष्ठाध्यायस्य चतुर्थपादस्य 31अधिकशततमं सूत्रं वर्तते। एवं किल? अतः परात् अन्तरङ्गस्य बलवत्वात् इति यदुच्यते तद् अत्र सङ्गच्छते वा न वा इति द्रष्टव्यमस्ति। यतोहि सम्प्रसारणापेक्षया इडागमस्य बलवत्वम् अत्र प्रतिपाद्यमानं वर्तते। इडागमविधायकं शास्त्रमत्र परतः वर्तते। सम्प्रसारणविधायकं शास्त्रं तु पूर्वं वर्तते। एवं किल? अतः अत्र अन्तरङ्गस्य बलवत्वम् इति वक्तव्यम्। यतोहि परशास्त्रं तदेव वर्तते। किं? वस्वेकाजात् घसाम्, येन इडागमः अत्र कृतः वर्तते इति भावः। अतः व्याख्यातुः एषा पङ्क्तिः चिन्तनीया इति मम भाति। अस्तु, कथयति अग्रे। नाम
एतां पङ्क्तिं पठित्वा भ्रमं न प्राप्नुवन्तु, तथापि अत्र इदम् एव अवगच्छन्तु यत् अन्तरङ्गत्वात् वस्वेकाजादघसाम् इत्यस्य पूर्वं प्रवृत्तिः भवति इति भावः। एवं किल, यतोहि वसोः सम्प्रसारणम् इति अन्तरङ्गशास्त्रं नास्ति, क्षन्तव्यः, परशास्त्रं नास्ति। एवं किल, अतः तत्र अवधानं किञ्चिदत्र कर्तव्यम् अस्ति अस्माभिः। सम्यक्। अत आह नाम अतः तत्र कथयति, नाम समाधानं कथयति। किम्? अन्तरङ्गोऽपीति, मूले पश्यन्तु, अन्तरङ्गोऽपि इडागमः सम्प्रसारणविषये न प्रवर्तते इति। सम्यक्। नाम अन्तरङ्गः अपि यः इडागमविषयः वर्तते सः सम्प्रसारणविषये न प्रवर्तते, तस्य सम्प्रसारणे कर्तव्ये आदौ प्रवृत्तिः न भवति इति भावः। कुतः? तत्र कारणं, तत्र उपायं दर्शयति। किं? कम् उपायं दर्शयति? अकृतव्यूहाः पाणिनीयाः, मूले पश्यन्तु, अकृतव्यूहाः इति परिभाषया, परिभाषाप्रकरणे अन्ते एषा परिभाषा अस्माभिः पठिता आसीत्, भवन्तः स्मरेयुः। अकृतव्यूहाः पाणिनीयाः, निमित्तं विनाशोन्मुखं दृष्ट्वा तत्कार्यं न कुर्वन्ति इत्यर्थः इति, तस्य अर्थः च अस्माभिः दृष्टः आसीत्, भवन्तः स्मरेयुः। एवं किल? तत्र कथयति यत् भविष्यता सम्प्रसारणेन वलादित्वस्य विनाशोन्मुखत्वात् इति भावः। नाम वस्वेकाजाद्घसामि इत्यनेन अपि यदि ईडागमः कर्तव्यः तर्हि तस्मै अपि वलादित्वम् अपेक्षितं वा न वा इत्यस्ति उच्यमानम्। अतः प्रकृते तत्र कथयति भविष्यता सम्प्रसारणेन, नाम यत् सम्प्रसारणं पश्चात् भविष्यति तेन वलादित्वस्य विनाशोन्मुखत्वात्, नाम वलादित्वमेव न लप्स्यते, कस्य? वस् इत्यस्य विनाशोन्मुखत्वात् इति भावः। वलादित्वम् एव न लप्स्यते यदि, तर्हि इडागमः अपि वस्वेकाजाद्घसाम् इत्यनेन कर्तुं नैव शक्ष्यते। अतः अकृतव्यूहाः पाणिनीयाः इति परिभाषां पुरस्कृत्य प्रकृते अन्तरङ्गः अपि इडागमः आदौ न प्रवर्तते, अपि तु सम्प्रसारणमेव आदौ अत्र प्रवर्तते। सम्प्रसारणं तु यदि प्रवृत्तं तर्हि परतः वलादित्वात्, नाम वलादित्वाभावात् वस्वेकाजाद्घसाम् इत्यस्य सूत्रस्य प्रवृत्तिरेव न स्यात् भोः इत्युच्यते। एवं खलु इति कश्चन विशेषः अत्र उच्यमानः वर्तते। वलादित्वम् इत्यस्य स्थाने तत्र बलादित्वम् इति जातं वर्तते। अतः तत् परिष्करणीयम् इति चिन्तयामि अहं। वलादित्वम् इति कथनीयं, यद्यपि वस्वेकाजाद्घसाम् इत्यत्र वलादि नाम आर्धधातुकस्येड् वलादेः इत्यतः वलादेः इत्यस्यापि अनुवर्तनं भवति इति तु द्रष्टव्यं भवेदेव। अतः एव कदाचित् व्याख्यात्रा तथा व्याख्यानं कृतं स्यात्। सप्तमाध्यायस्य द्वितीयपादस्य 35 सूत्रं किम्? आर्धधातुकस्येड् वलादेः, तत्रैव 67तमं सूत्रम् इदं वर्तते, वस्वेकाजाद्घसाम्। अतः ततः तस्य अनुवर्तनं स्यादेव। अत एव व्याख्यात्रा तथा अत्र उच्यमानं वर्तते। नाम सम्प्रसारणं यदि जातं तर्हि तु उकारः वकारस्य स्थाने आगतः भविष्यति। उकारश्च यदि आगतः तर्हि तु तत्र इडागमः भवितुं नार्हति, वलादिपरकत्वाभावात् इति भावः। अतः
अकृतव्यूहाः पाणिनीयाः इत्यनेन इदमुच्यते। यद्यपि अन्तरङ्गः अस्ति इडागमः, तथापि आदौ न प्रवर्तते, आदौ सम्प्रसारणमेव प्रवर्तते। सम्प्रसारणं तु यदि प्रवृत्तं तर्हि इडागमो न भवति। तर्हि का स्थितिः लभ्यते? सेद् उस्, सेदुस्, शस्, शसः अस् अवशिष्यते। सेदुस् अस्, सेदुसस् षत्वं, सेदुषस् सस्यऋत्वविसर्गे सति सेदुषः इति रूपं तत्र द्वितीया विभक्तेः बहुवचने सम्प्राप्तं भवति इति भावः। समीचीनम्। इदानीं भवन्तः स्मरेयुः, पुरा तत्र परिभाषाप्रकरणस्य अन्ते किञ्च शब्दाधिकारे एव क्वचित् उक्तमासीत् अकृतव्यूहाः पाणिनीयाः इति परिभाषा निर्मूला निष्फला च इति सेदिवशब्दनिरूपणावसरे हलन्ताधिकारे मूले एव स्पष्टी भविष्यति। सम्यक्। मूले न क्षन्तव्य, सेदिवश् शब्दनिरूपणावसरे कथयिष्यामः इति उक्तम्। नाम एषा परिभाषा अनपेक्षिता, अस्याः अपेक्षैव नास्ति इति यद्यपि मूले तु नोक्तं, परन्तु व्याख्यायां सः विषयः उक्तः वर्तते। व्याख्यायामपि शब्देन्दुशेखर इति ग्रन्थस्य विचारान् आदाय व्याख्याता अग्रे कथयन्नस्ति। मूले तु उक्तः विषयः एतावता सम्पन्नः भवति। नाम सेदुषः इति रूपं साधु वा, सेद्युषः इति रूपं साधु वा इति मूले तु परिहारः उक्तः। सम्यक्। अधुना तावत् अग्रे तत्र अस्याः परिभाषायाः आवश्यकता एव नास्ति। प्रकारान्तरेण प्रकृते इटः निवृत्तिः भवति, अथवा इटः सकाशात् लब्धस्य यणः निवृत्तिः भवति। सम्यक्। तद्विषये अग्रे इदानीं कथयिष्यते। उदग्रन्थस्थः विषयः भवति, तथापि वयं यथामति एतं विषयं श्रोतुं यत्नं कुर्मः, अवगन्तुं च यत्नं करिष्यामः। भवतु। एतेन व्याजेन द्वित्राः नूतनाः अपि विषयाः तत्र अस्माभिः ज्ञाताः भविष्यन्ति। अग्रे कथयति, वस्तुतस्तु प्रथममपि सेदिवस् शब्दादेव सुबुत्पत्तिरस्तु। नाम आदौ अत्र सम्प्रसारणं क्रियते, ततः परम् इडागमः न भवति इति खलु उच्यते। न, आदौ अत्र इडागमः एव भवतु, यथा शास्त्रं प्रवर्तताम्। अन्तरङ्गत्वात् इडागमः एव अत्र प्रवर्तताम्। तदेव उक्तं, वस्तुतस्तु प्रथममपि सेदिवस् शब्दादेव सुबुत्पत्तिरस्तु। नाम सेदिवस् इति शब्दादेव प्रकृते सुबुत्पत्तिः भवतु। उक्तं, तथापि वकारस्य सम्प्रसारणे उत्वे कृते। तदा अकृतव्यूहाः इति नास्ति चेदपि कथम् अत्र समाधानम् इति कथ्यमानं वर्तते। तथापि वकारस्य सम्प्रसारणे, नाम सेदिवस् सु इत्यवस्थायां वकारस्य स्थाने क्षन्तव्यः, सेदिवस् शस् इति अवस्थायां शसः अस् अवशिष्यते। वकारस्य सम्प्रसारणं का स्थितिः जाता? सेदि उ अस् अस् पूर्वरूपं, सेदि उस् अस्। सम्यक् कथयति, सम्प्रसारणे उत्वे कृते यणि सत्यपि यण विधीयतां। का स्थितिः लब्धा? सेद् य
उस् अस् सम्यक् कथयति सम्प्रसारणस्य बहिरङ्गत्वेन असिद्धत्वात्। एवं खलु? नाम सम्प्रसारणं यदत्र कृतं वर्तते तत्तु बहिरङ्गं वर्तते, तत्तु असिद्धत्वं वर्तते, तस्य तु असिद्धत्वं वर्तते, तत्तु कृतमपि अकृतमिव वा न वा? बहिरङ्गत्वेन असिद्धत्वात्। तर्हि बहिरङ्गत्वेन यदि असिद्धत्वम् अस्ति तर्हि तत्र सम्प्रसारणत्वेन उकारः एव नास्ति अग्रे। कस्याम् अवस्थायां? सेदि उस् अस् इत्यवस्थायां। बहिरङ्गत्वेन तत्र किं वर्तते? सेदि वस् उस् इत्येव वर्तते, सेदि वस् अस् इत्येव वर्तते। कथयति? तर्हि वकारः परतः लभ्यते किल असिद्धत्वेन, यतोहि सम्प्रसारणं न जातं वर्तते असिद्धत्वात्। कथयति? लोपोऽव्योर्वलि इति लोपे। इदानीं यकारस्य लोपः भविष्यति, यतोहि वलपरकत्वं लभ्यते, यतोहि सम्प्रसारणस्य तु बहिरङ्गत्वेन असिद्धत्वं वर्तते। अतः परतः वकारमेव पश्यति। एषः यः इट् वर्तते सः, यश्च तत्र एषः यः यणविहितः वर्तते, यः इकारस्य स्थाने कृतः वर्तते। अतः यकारात् वल् परकत्वं लभ्यते इति कृत्वा कथयति लोपोऽव्योर्वलि इति लोपे। नाम लोपोऽव्योर्वलि इत्यनेन इटः सकाशात् यणं विधाय, नाम इटः यणं विधाय यः यकारः लब्धः वर्तते तस्य लोपः भवति। सम्यक्? अतः किं लभ्यते? सेद् उस्। नाम यणः दृष्टौ असिद्धत्वं वर्तते, अस्मद्दृष्टौ तु तत्र सम्प्रसारणमस्ति एव। अतः सेद् उस् इति रूपं सिद्धं। नाम सेदुस् अस्, सेदुसस् षत्वं, सेदुषस् सस्य ऋत्वे विसर्गे सति सेदुषः इति रूपं सिद्धं भवति। सम्यक्? तर्हि का वा अपेक्षा भवतः अकृतव्यूहाः पाणिनीयाः इत्यस्याः कल्पनायाः अस्य अनपेक्षितस्य वचनस्य तत्र कथनम् एव व्यर्थं वस्तुतः इति उच्यमानं वर्तते। एवं किल? इदानीम् अत्र कश्चन अन्यः विचारः अपि उच्यमानः वर्तते। यद्यपि मूले उक्तं समाधानं खण्डितं, प्रकारान्तरेण एव समाधानं कृतम्, अकृतव्यूहाः पाणिनीयाः इत्यस्याः अपेक्षा एव नास्ति, परन्तु तत्र पुनः पूर्वोत्तरपक्षपूर्वकं केचन विषयाः अग्रे उच्यमानाः वर्तन्ते, तेऽपि श्रोतव्याः। नाम तत्र अग्रे पङ्क्तिः आदौ पठामः, ततः परं के विशेषाः सन्ति तानपि श्रोतुम् अवगन्तुं च यत्नं कुर्मः। कथयति? न च नाजानन्तर्ये बहिष्त्वप्रक्लृप्तिः इति निषेधः शङ्क्यः। उत्तरकालप्रवृत्तिके अजानन्तर्ये एव तत्प्रवृत्तेः अभ्युपगमात्। इह च उत्तरकालप्रवृत्तिके वलिलोपे तदभावात्। एवं खलु? किञ्च कृते इति सम्प्रसारणप्रवृत्तावपि वलादित्वरूपनिमित्तनिवृत्त्या इटो निवृत्तौ स्वेदुष इति निर्बाधम् निमित्तापाये नैमित्तिकस्याप्यपायः इति न्यायात्। किञ्च कृते इत्यतः अग्रे विषयः इतोपि आरप्स्यते, परन्तु ततः पूर्वं या पङ्क्तिः आरब्धा का? न च नाजानन्तर्ये बहिष्त्वप्रक्लृप्तिः इति निषेधः शङ्क्यः। अस्याः पङ्क्तेः अर्थबोधः कर्तव्यः अस्ति। अस्याः पङ्क्तेः कः अर्थः इति चेत् अर्थः तदैव स्पष्टः भविष्यति यदि अत्र या परिभाषा उक्ता वर्तते तस्याः परिभाषायाः सामान्यतया अर्थः अस्माकम् अवगतः स्यात्। सा का परिभाषा?
सा परिभाषा भवति अत्र नाजानन्तर्ये बहिष्ट्वप्रक्लृप्तिः इति। एषा परिभाषा एतावता मूले नागता वर्तते। अग्रे क्वचित् आयास्यति यदि द्रक्ष्यामः, परन्तु प्रकृते सद्यः वर्तमाने प्रकरणस्य अवगमनाय वयं समग्रेण यत्नेन एतां परिभाषाम् अवगन्तुं प्रयासं कुर्मः। सम्यक्। अस्याः परिभाषायाः सामान्येन अर्थम् आवश्यकता च उच्यते। तत्र एकः प्रयोगः वर्तते, अक्षद्यूः। कः प्रयोगः? अक्षद्यूः। सम्यक्। तत्र अक्ष दिव् इति नाम अक्ष उपपदपूर्वकः दिव् इति धातुः भवति। सम्यक्। तस्मात् नाम क्विप् प्रत्ययः, क्विवादिप्रत्ययो भवति, ततः सुप्रत्ययः भवति, सु इति प्रत्ययो भवति। तत्र अक्षदिव् इत्यवस्थायां यः दिव् इति वर्तते खलु, तस्य यः वकारः वर्तते तस्य वकारस्य स्थाने छोः षूडनुनासिके इत्यनेन सूत्रेण, छोः षूडनुनासिके च इत्यनेन सूत्रेण ऊठ् इति आदेशः भवति, ऊठ् इति सम्प्रसारणं भवति। अक्ष दि ऊ। सम्यक्। तदनन्तरं तत्र दि इत्यत्र यः इकारः वर्तते, ऊ च यः वर्तते, नाम ऊठः ऊ इति अचरूपः यदा परतः भवति ततः दि इत्यस्य यः इकारः वर्तते तस्य स्थाने यण् भवति, यकारः आगच्छति। का स्थितिः जायते? अक्ष द य ऊ, अक्षद्यू, सुप्रत्ययः सस्य ऋत्वविसर्गे सति अक्षद्यूः इति रूपं सिद्धं भवति। सम्यक्। इदानीं प्रकृते ऊठ् यः वर्तते, यः छोः षूडनुनासिके च इत्यनेन विहितः, सः अस्ति बहिरङ्गः। यण् अस्ति तत्र अन्तरङ्गः। एवं खलु? ऊठ् यः वर्तते सः क्विपः अपेक्षां करोति। सम्यक्। यण् यः वर्तते सः ऊठः अपेक्षां करोति, नाम ऊठः यः ऊकारः वर्तते सः अजरूपः यदा परतः भवति तदा एव खलु यण् सम्भवति, अन्यथा कथम्? परन्तु प्रकृते यः ऊठ् वर्तते सः यण् इत्यपेक्षया बहिरङ्गः वर्तते। अल्पापेक्षत्वं बहिरङ्गम् इति कृत्वा अथवा बहिर्भूतस्य कस्यचित् निमित्तस्य अपेक्षत्वात् वा यण् तु अन्तरङ्गं भवति। अतः असिद्धं बहिरङ्गम् अन्तरङ्गे इत्यनेन ऊठ् असिद्धो भवति। सम्यक्। ऊठ् यदि असिद्धः अस्ति तर्हि अक्षदि व इत्यत्र, नाम व स्थाने उ अस्ति, परतः असिद्धत्वात्, नाम ऊठः असिद्धत्वात् ऊरूपः अजेव नास्ति, यण् अस्ति, क्षन्तव्यः वकारः अस्ति हल् रूपः, तस्मिन् परतः तु दि इत्यस्य यण् भवितुं नार्हति। दि इत्यत्र विद्यमानस्य इकारस्य यण् भवितुं नार्हति। यण् भवितुं नार्हति तर्हि अक्षद्योः इति रूपं साधयितुं न शक्यते। अतः तत्र उच्यते किं? नाजानन्तर्ये बहिष्ट्वप्रक्लृप्तिः इति। तर्हि एषा परिभाषा आगत्य तत्र ऊठं सिद्धं करोति। कथं सिद्धं करोति? तत्तु अस्याः परिभाषायाः अर्थज्ञानात् परमेव अस्माकं स्पष्टं भविष्यति। अतः अस्याः परिभाषायाः अर्थं वयम् अग्रिमे पाठे द्रक्ष्यामः।
एतां परिभाषाम् अवगत्य तस्याः उदाहरणे सङ्गतिं दृष्ट्वा तस्याः प्रकृते कथं प्रवृत्तिः नास्ति इति यद् व्याख्यायाम् उच्यमानं वर्तते तत्पश्चात् वयं द्रक्ष्यामः। ततश्च पुनः अत्र अकृतव्यूहाः पाणिनीयः इत्यस्याः परिभाषायाः अनपेक्षामेव वयं प्रतिपादयिष्यामः। अद्यतनपाठः तावत् अत्रैव उपसंह्रियते। एतं विचारं पुनः संस्मृत्य अग्रिमविचारेषु प्रवेक्ष्यामः अग्रिमे पाठे। एवञ्च अत्रैव मङ्गलं मुनित्रयं नमस्कृत्य दुक्तिः परिभाव्य च वैयाकरणसिद्धान्तकौमुदीयं विरच्यते। एवञ्च हलन्तपुल्लिङ्गप्रकरणस्यास्य अस्माकं क्रमे तत्र 86तमः पाठः सम्पन्नतां गतः। नमः सर्वेभ्यः श्रोतृभ्यः।